श्री आदित्य कवचम उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् सुरासुरैः सदा वन्द्यम् करस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचम् सदा गृणही पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्तासो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविसाम्पतिः पादो बृहत् सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकं स्वामीन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन्भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्यकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् सुरासुरैः सदा वन्द्यम् करस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचम् सदा गृणही पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्तासो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविसाम्पतिः पादो बृहत् सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकं स्वामीन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन्भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं
तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनि श्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं सुरासुरैः सदा वन्द्यं घरस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा गृणहि पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहष्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्तासो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविसाम्पतिः पादो बृहस्सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकं स्वामीन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत्प्रणमन्भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनि श्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं सुरासुरैः सदा वन्द्यं घरस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा गृणहि पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहष्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्तासो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविसाम्पतिः पादो बृहस्सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकं स्वामीन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत्प्रणमन्भुवि कृताञ्जलिपुटो भूत्वा
सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्तकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकं वाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं सुरासुरैः सदा वन्द्यं घरस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणहि पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहष्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्तासो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविसाम्पतिः पादो बृहस् सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकं स्वामीन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत्प्रणमन्भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्तकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकं वाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं सुरासुरैः सदा वन्द्यं घरस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा घृणहि पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहष्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्तासो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविसाम्पतिः पादो बृहस् सदा पातु मित्रोऽपि सकलं वपुः
वेदत्रयात्मकं स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन संतुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत्प्रणमन्भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्तकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं सुरासुरैः सदा वन्द्यं घरस्य परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृणहि पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहष्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्तासो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविसाम्पतिः पादो बृहत् सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकं स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चित् देदरूपः प्रभाकरः स्तोत्राणेन संतुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत्प्रणमन्भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्तकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं सुरासुरैः सदा वन्द्यं घरस्य परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृणहि पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहष्करः पातु हस्तो
हृदयं पातु भानुमान, मध्यं च पातु सप्तासो, नाभिं पातु नभो मणिः, द्वादशात्मा कटिं पातु, सविता पातु सकृणी, उरु पातु सुरश्रेष्ठो, जानुनी पातु भास्करः, जंगे पातु च मार्तण्डो, गलं पातु तविसाम्पतिः, पादो बृहस्य सदा पातु, मित्रोऽपि सकलं वपुः, वेदत्रयात्मकं स्वामिन् नारायण जगत्पते, अयातयामं तं कञ्चित् देदरूपः प्रभाकरः, स्तोत्राणेन सन्तुष्टो वालखिल्यादिभिर्वृतः, साक्षादेदमयो देवो रथारूढः समागतः, तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन्भुवि, कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा, वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च, ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं, सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं, सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं, मुनिमध्यापयामाश प्रथमं सविता स्वयं, तेन प्रथमदत्तेन वेदेन परमेश्वरः, याज्ञवल्क्यो मुनिश्रेष्ठः, कृत्तकृत्यो भवत्तदा, ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधो, इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं, यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते, वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्, उदयाचलमागत्य वेदरूपमनामयम्, तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं, सुरासुरैः सदा वन्द्यं करस्य परिवेष्टितं, ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा, कृणहि पातु शिरोदेशं सूर्यः फालं च पातु मे, आदित्योलोचने पातु श्रुति पातु प्रभाकरः, घ्राणं पातु सदा भानुः, अर्कः पातु मुखं तथा, जिह्वां पातु जगन्नाथः, कण्ठं पातु विभावसुः, स्कन्धो ग्रहपतिः पातु, भुजो पातु प्रभाकरः, अहष्करः पातु हस्तो, हृदयं पातु भानुमान्, मध्यं च पातु सप्तासो, नाभिं पातु नभो मणिः, द्वादशात्मा कटिं पातु, सविता पातु सकृणी, उरु पातु सुरश्रेष्ठो, जानुनी पातु भास्करः, जंगे पातु च मार्तण्डो, गलं पातु तविसाम्पतिः, पादो बृहस्य सदा पातु, मित्रोऽपि सकलं वपुः, वेदत्रयात्मकं स्वामिन् नारायण जगत्पते, अयातयामं तं कञ्चित् देदरूपः प्रभाकरः, स्तोत्राणेन सन्तुष्टो वालखिल्यादिभिर्वृतः, साक्षादेदमयो देवो रथारूढः समागतः, तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन्भुवि, कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा, वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च, ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं, सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं, सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं, मुनिमध्यापयामाश प्रथमं सविता स्वयं, तेन प्रथमदत्तेन वेदेन परमेश्वरः, याज्ञवल्क्यो मुनिश्रेष्ठः, कृत्तकृत्यो भवत्तदा, ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधो, इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं, यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते, वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्, उदयाचलमागत्य वेदरूपमनामयं, तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं, सुरासुरैः सदा वन्द्यं करस्य परिवेष्टितं, ध्यायन् स्तुवन् पठन्नाम यस्य सूर्यकवचं सदा, कृणहि पातु शिरोदेशं
सूर्यः फालं च पातु मे, आदित्यो लोचने पातु, श्रुति पातु प्रभाकरः, घ्राणं पातु सदा भानुः, अर्कः पातु मुखं तथा, जिह्वां पातु जगन्नाथः, कंठं पातु विभावसुः, स्कन्धो ग्रहपतिः पातु, भुजो पातु प्रभाकरः, अहष्करः पातु हस्तो, हृदयं पातु भानुमान, मध्यं च पातु सप्तासो, नाभिं पातु नभो मणिः, द्वादशात्मा कटिं पातु, सविता पातु सकृणी, उरु पातु सुरश्रेष्ठो, जानुनी पातु भास्करः, जंगे पातु च मार्तण्डो, गलं पातु तविसाम्पतिः, पादो बृधः सदा पातु, मित्रोऽपि सकलं वपुः, वेदत्रयात्मकं स्वामिन् नारायण जगत्पते, अयातयामं तं कञ्चित् देदरूपः प्रभाकरः, स्तोत्राणेन सन्तुष्टो वालखिल्यादिभिर्वृतः, साक्षादेदमयो देवो रथारूढः समागतः, तं दृष्ट्वा सहसोत्थाय दण्डवत्प्रणमन्भुवि, कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा, वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च, ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं, सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं, सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं, मुनिमध्यापयामाश प्रथमं सविता स्वयं, तेन प्रथमदत्तेन वेदेन परमेश्वरः, याज्ञवल्क्यो मुनिश्रेष्ठः, कृत्तकृत्यो भवत्तदा, ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधो, इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं, यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते, वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयं, तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं, सुरासुरैः सदा वन्द्यं घरस्य परिवेष्टितं, ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा, गृणहि पातु शिरोदेशं, सूर्यः फालं च पातु मे, आदित्यो लोचने पातु, श्रुति पातु प्रभाकरः, घ्राणं पातु सदा भानुः, अर्कः पातु मुखं तथा, जिह्वां पातु जगन्नाथः, कंठं पातु विभावसुः, स्कन्धो ग्रहपतिः पातु, भुजो पातु प्रभाकरः, अहष्करः पातु हस्तो, हृदयं पातु भानुमान, मध्यं च पातु सप्तासो, नाभिं पातु नभो मणिः, द्वादशात्मा कटिं पातु, सविता पातु सकृणी, उरु पातु सुरश्रेष्ठो, जानुनी पातु भास्करः, जंगे पातु च मार्तण्डो, गलं पातु तविसाम्पतिः, पादो बृधः सदा पातु, मित्रोऽपि सकलं वपुः, वेदत्रयात्मकं स्वामिन् नारायण जगत्पते, अयातयामं तं कञ्चित् देदरूपः प्रभाकरः, स्तोत्राणेन सन्तुष्टो वालखिल्यादिभिर्वृतः, साक्षादेदमयो देवो रथारूढः समागतः, तं दृष्ट्वा सहसोत्थाय दण्डवत्प्रणमन्भुवि, कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा, वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च, ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं, सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं, सप्तब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं, मुनिमध्यापयामाश प्रथमं सविता स्वयं, तेन प्रथमदत्तेन वेदेन परमेश्वरः, याज्ञवल्क्यो मुनिश्रेष्ठः, कृत्तकृत्यो भवत्तदा, ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधो, इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं, यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते,
वेदार्थ ज्ञान संपन्नस सूर्य लोकम वाप्रुयात। इति श्री स्कंद पुराणे गौरीखंडे आदित्य कवचम संपूर्णम्।